दशकं 12 उतध्य जननं पुन्नागवराळि रागम्। पुरा द्विजः कश्चन देवदत्तो नाम प्रजार्थं तमसा समीपे कुर्वन्मखं गोभिलशापवाचा लेभे सुतं मूढमनन्तदुःखः। उतध्य नामाववृधे स बालो मूढस्तु दृष्टं न ददर्श किञ्चित् श्रुतं न शुश्राव जगादनैव पृष्टो न च स्नानजपादिचक्रे इतस्ततोटन् समवाप्तगङ्गो जले निमज्जन् प्रपिबंस्तदेव वसन्मुनीनामुटजेषु वेदमन्त्रांश शृण्वन् स दिनानि निन्ये क्रमेण सत्सङ्गविवृद्धसत्त्वः सत्यव्रतः सत्यतपाश्च भूत्वा नासत्यवाक् तत्कृपया समूढोऽपि उन्मीलितान्तर्नयनो बभूव। कुलं पवित्रं जननी विशुद्धा पिता च सत्कर्मरतः सदा मे मया कृतं नैव निषिद्धकर्म तथापि मूढोऽस्मि जनैश्च निन्द्यः। जन्मान्तरे किं नु कृतं मया घं किं वा न विद्यार्थिजनस्य दत्ता ग्रन्थोऽप्यदत्तः किमु पूज्य पूजा कृतं न किं वा विधिवन्न जाने नाकारणं कार्यमितीर्यते हि दैवं बलिष्ठं दुरतिक्रमं च ततोऽत्र मूढोऽपि विफलीकृतोऽस्मि वन्द्यध्रुवन्निर्जलमेघवच्च इत्यादि संचिन्त्य वने स्थितः स कदाचिदेकं रुधिराप्लुताङ्गं भीभत्सरूपं गिरिमेष पश्यन् अय्यय्य इत्यत्स्वनमुच्चचार शरेण विद्धः स किरिर्भयार्तः प्रवेपमानो मुनिवासदेशे अन्तर्निकुञ्जस्य गतश्च दैवात् अदृश्यतामापभयार्तिहन्त्री विनामकारं च विना च भक्तिम् उच्चार्य वाग्बीजमनुं पवित्रं प्रसन्नबुद्धिः कृपया तवैषा बभूव दूरीकृत सर्वपापः नाहं कविर्गानविचक्षणो न नटो न शिल्पादिषु न प्रवीणः पश्यात्र मां मूढमनन्यबन्धुं प्रसन्नबुद्धिं कुरु मां नमस्ते शरणमसि सुराणां सिद्धविद्याधराणां मुनिमनुजपशूनां दस्युभिस्त्रासितानां नृपतिगृहगतानां व्याधिभिः पीडितानां त्वमसि शरणमेका देवि दुर्गे प्रसीद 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 सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। जयादिपराशक्ति की जय।